श्रीशनैश्चरस्तव राजः नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा
ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्यां शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा
धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः
धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्यां शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु
भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्यां शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु
कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु
शिखिकण्ठनिभः श्रुतिं ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुतिं
ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मस्रर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्ष्यदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्यां शमी पुष्पाक्षताम्बरेः विधाय लोह प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा।